ध्यानम्। ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्ददामि भगवद्गीते भवद्वेषिणी। नमोस्ते व्यास विशाल बुद्धे पुल्लारविन्दाय तपत्र नेत्र येन त्वया भारत तैलपूर्णः प्रज्वालितो नाणमय प्रदीपः प्रपन्न पारिजाताय तोत्रवेत्रैः पानये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुदं देवं कंसचाणूरमर्दनं देवगी परमानन्दं कृष्णौ वन्दे जगद्गुरुं। भीष्मद्रोणदडजयत्रदजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमगरा दुर्योधनावर्दिनी सोत्तीर्णा खलु पाण्डवैरणनदी कैवत्तः केशव पाराचर्यवशः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानगकेशरं हरिकदा लम्बोदनाबोधितं लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयात् भारत पङ्कज कलिमल प्रध्वंसिन श्रेयसे मुखं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपया तमहं वन्दे परमानन्दमाधवम् यं ब्रह्मा वरुणेन्द्र रुद्रमरुदः स्तुन्वन् दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ज्ञानावस्थितकदेन मनसा पश्यन्ति यै योगितः यस्यान्तन्न विदुः सुरगणाः देवाय तस्मै नमः। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णो पदम् अवाप्नोति भयशोकादिवर्जितः। गीतादयनशीलस्य प्रायाणामपरश्च नैव सन्धिः पापानि पूर्वजन्मकृतानि च। मलनिर्मोषनं पुंसां जलस्नानं दिने दिने सकृद्गीतामृतस्नानं संसारमलनाशनं। गीतासु गीता गन्तव्य किमनन्यशास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखभस्मात् विनिश्रुता। भारतामृत सर्वस्वं विष्णु वक्रात् विनिश्रुतं गीता गंगोतकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दोक्ता गोपालनन्दनः पार्थो वत्स सुधीर् भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेवा। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनै योगी ध्यानगम्यं वन्दे विष्णुभवभयकरं सर्वलोकैकनाथम्। गीता ध्यानं सम्पूर्णम्। ओम श्री परमात्मने नमः। अद श्रीमद्भगवद्गीता अद प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामकः पाण्डवश्चैव किमकुर्वद सञ्जय।
सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्य स मुपसंगम्य राजा वशनम् अब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमगतिं समूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुति युयुधानो विराडश्च द्रुपदश्च महारथः दृष्टकेतुश्चेति दानः काशीराजस्य वीर्यवान् पुरुजित् कुन्दिभोजस्य चैब्य च नरपुङ्गवः युधाम युधामन्यश्च विक्रान्तः युद्धमौचाश्च वीर्यवान् सौभद्रो द्रौपदेया च सर्व एव महारथः अस्माकन्तु अस्माकन्तु विशिष्टाये तान्नियोद्विज अस्माकन्तु विशिष्टाये तान्निबोध ध्वजितं नायकम मम सन्न्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मं च कर्णश्च कृपश्च समिञ्जयः अश्वत्थाम विकर्णश्च तदैव च अन्ये च बृहश्च शूराः मर्तते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे विशारदः विशारदाः अपर्याप्तं तस्माकं फलं भीमश् प्रदीक्षितं पर्युप्तं त्विदमे देशां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यदा वस्थिताः भीमामेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सर्वज्ञ तस्य सर्वज्ञं वर्षं गुरुवृत्तपितामहः सिंहनादं विनोद्योजैः सङ्गं दद्मो प्रतापवान् ततः सङ्गाच पेयर्च पनवानः गोमुखः सगैवाभ्याः सहैवाभ्ये हन्यन्त सस्तप्स्तु मुले भवत् तदस्तु स्वेदैर्घैर्युक्ते मगधि सन्यन्ने स्थितौ माधवः पाण्डवश्चैव दिव्यो सङ्गौ परदत्मतुः पाञ्चशन्यं ऋषिकेशः धनञ्जयः पौण्ड्रं दद्मो महाशङ्गं भीमकर्मा भृगोदरः अनन्दविजयं राज कुन्दिपुत्रो युधिष्ठिरः नकुलः सखा देवस्य सुघोषमणिपुष्पकौ गायश्च परमेश्वासः वासः सिगण्डी च महोरथः दृष्टद्युम्नो विराडश्च सात्यकि सात्यकिच्चापराजितः द्रौपदेया च सर्वस्य प्रतिविपते सौभद्र च महाबाहु सङ्गं तत्मो पृथक् सघोषधार्तराष्ट्रान् हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अदौ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसंवादे धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यं मिदवाहन महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युते या यावदेतान् निरीक्षेऽहं योद्धुकामानवस्थितान्
कैर्मया सह योद्धव्यम् अस्मिन् समुच्यते समुच्यमे यो योत्स्य योत्स्यमाना नैवे वेक्षहं ये तेऽत्र समागताः ता- तार्तराष्ट्रस्य दुर्बोधहे युद्धे प्रियशिकीर्षः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेश केशन भारत सेनयोरुभयोर्मध्ये स्थापितव रथोत्तमम् स्थापितव रथोत्तमं भीष्मद्रोण प्रमुदः सर्वेषां च महिषिताम् उवास पार्थ पश्यैतां समेवेतान् गुरुनित तात्र तत्र पश्य स्थितां पार्थः पार्थः पितॄनत पितामहान् आचार्यान् मातुलान् त्रात्रोन् पुत्रान् पौत्रान् सुगिंस्तथा स्वशुरान् सुहृदश्चैव येनयोरुभयोरपि तान् तान् समीक्षय स कौन्तेयः सर्वान् बन्धून् वस्थितान् कृपया परया विशिष्टः विषिदन्नितम् अब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सं समवस्थितं सीदन्ति मम गात्राणि मूलं मुखं च परिशुष्यति वेप वेपतुश्च शरीरमे रोमहर्षश्च जायते काण्डीवं संस्रंसते हस्तात् त्वच्चैव परितहते न शक्नो न शक्नो न शक्नोम्यवस्थातुं प्रमदीव च मे मनः निमित्यानि च पश्यामि विपरीतानि केशव न श्रेयो तु न च श्रेयोनुपश्यामि हत्वा स्वजनं महाहवे न काङ्केश विजयं कृष्ण न च राज्यं सुगानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोः सुगानि च तैमेव स्थिता युद्धे प्रणांस्त्यक्त्वा धनासिन आचार्य पुत्रः तथैव च पितामहः मातुला स्वसुरा पौत्रा पौत्राः शाला सम्बन्धिनस्तथा एतान् एतान्न हिन्दु एना एतान्न हिन्दुमिच्छामि गणतोऽपि मधुसूदन अभित्रैलोक्य राज्यस्य हेतो किन्नु महि कृते नित्यदार्तराष्ट्रान् निहत्य दार्तराष्ट्रनः का प्रीत्य स्याज् जनार्दन पाप मे वाश्रेय तस्मान् हैत्वा नाथ दायिनः तस्मात् नार्हा वयं हन्तुं दार्तराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यत् पश्यन्ति लोभा बहद चेतसः कुलक्षयकृतं दोषं मित्रद्रोह च पादकं कथं न कथं न मस्यामि हि पापा तस्मात् निवर्तितुं कुलक्षयकृतं दोषं
प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणक्ष्यन्ति कुलधर्मा सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मो भयवत्युदः वत्युत अधर्मपि भवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः त्रि स्त्रीषु तुष्टासु वार्ष्णेन जायते वर्ण संक्रह संकरो नरकायैव कुलग्नानां कुलस्य च पतन्ति भीतरो हेषां लुप्तपिण्डोदकक्रियाः दोषैरेहै कुलग्नानां वर्णसंकारकारकी उद्यत् उत्साद्यन्ते जातिधर्माः कुलधर्माः शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवदित्यनु शुश्रुम अहोद अहो अहोपदमहत्पापां कर्तुं व्यवसिता वयं यज्ञ सुगलोपेन हन्तुं स्वजनमुद्यताः यदि मां यदि माम् अप्रतिकारम् अस्तरं शस्त्रपाणयः दास्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवं मुक्त्वार्जुनः सङ्गये रतो बस्त उभाविशत् विसृजस्य विसृजस्य चरं साबं चोग संविघ्न मानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। ओम श्री परमात्मने नमः। अद श्रीमद् भगवद गीता अत तृतीयोऽध्यायः सांख्य योगः। संजय उवाच तन्तता कृपयाविष्टम् अश्रुपूर्णाकुलेशनं विषीतन्दमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवान् उवाच कुतस्त्वा कश्ममलं मिथं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकर्मर्जुन क्लैब्यं मास्मगमपार्थ नैदत्व्युपपद्यते शूद्रं हृदय दौर्बल्यं त्यक्तो विष्टपरन्तप। अर्जुन उवाच कथं भीष्ममहं सङ्गे द्रोणाञ्च मधुसूदन इषुभिः प्रतियोत्सामि भूजाहावरि सूदन सूदन गुरुण हत्वा हि महानुभावान् श्रेयो भोक्तुं वैश्यमभिह लोके हत्वार्थकामाप्तु गुरुणि हैव पुञ्जीय भोगान् रुधिरप्रदिक्तान् न चैतद्विद्मक कदरन्दो हरियः यद्वा जयमे यदि वा नो जयोयुः यानेव हत्वा न जिजीविषामः देवस्थिता प्रमुखे तार्थ राष्ट्रः कार्पण्यदोषापहद स्वभावः पृच्छामि त्वं धर्म सम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे निश्यस्तेऽहं शान्तिमां त्वं प्रपन्नं न हि प्रवक्ष्यामि ममापनुयात् यच्छोगमुच्छोषणमिन्द्रियाणाम् अवाप्य पुमावद वसपत्नमृतं राज्यं सुराणामभि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दं मुक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः बृहसन्निव भारत सेनयोरुभयोर्मध्ये विषितन्दमिदौ वशः श्रीभगवानुवाच असोष्यानन् वशोस्तस्त्वं
वशोस्तस्त्वं प्रज्ञावातां स भाषये कथा सुनकथा सुंच नानुशोतन्ति पण्डिताः न न त्वेवाहं चाधुनासं नतीवं न मे जनाधिपाः न चैव न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यदा देहे कौमारं यौवनं जरा तदा प्रति प्रतिः धीरस्तत्र न मुह्यति मात्रा स्पर्शाद कौन्तेय शीतोष्णसुखदुःखदाः आगमाबायिनो नित्याः तां स्थिदीक्ष्यव भारत दीक्षस्व भारत यं हि न त्वय् यं हि न त्वय् यन् एते पुरुषर् पुरुषर् पुरुषर्षभ समदुःखसुगं धीरं सोमृतत्वाय कल्पते नास्तो विद्यते पावक नाभावो विद्यते स्ततः उभयोरपि दृष्टोऽन्तः त्वनयोस्तत्त्वदर्शिभिः अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हसि अन्धत्वन्त इमे देहाः नित्यस्युक्ताः शरीरिणः अनाशिष्णो ब्रह्मेष्य अनाशिष्यो प्रमेयस्य तस्मात् युध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ द्वौ न विजानीतः नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् कदाचित् नायं भूत्वा भविता वा भूयः अशो अजो नित्यः शाश्वतोऽयं पुराणः नैहन्यते हन्यमाने शरीरे वेदा विनाशनं नित्यं येनं अजमव्ययं कथं स पुरुषः पार्थ कं खादयति हन्तिकं वांस व- व- वसांसि जीर्णानि यथा विहाय नवानि कृन्नानि नरोपराणि तदा शरीराणि विहाय जीर्णान् अन्यानि सय्यादि नवानि देहि न नैनं चिन्तन्ति शस्त्राणि नैनं दहति भावहः न च नैनं यन्तयापः न शोषयति मारुतः अच्छेत्योऽयमदाह्योऽयम् अक्लेत्यो योषय एव च नित्यः सर्वगतस्थाणु अशलोऽयं स्थाननः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्यो च मुच्यते तस्मातेवं नैवं नानुशोषितुमर्हसि अच्छैनन् नित्यजातं नित्यं नित्यं वा मन्यते स्मृतं मन्यसे स्मृतं तथापि त्वं महाबाहो नैवं शोषितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृदस्य च तस्मादपरिहार्येते न त्वं सोढुमर्हसि न त्वं शोषितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तामध्यानि भारत निधनान्येव तत्र का परिदेवनाम् आचार्यवत् पश्यन्ति कश्चेनम् आचार्यवत् वतति तैव सान्यक आचार्यवश्चैनं
मन्यः शृणोति धृत्वाप्येन वेद न चैव कश्चित् ये हि नित्यमवाप्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोषितुमर्हसि स्वधर्म अभिचावेक्ष्य न न विकम्पितुमर्हसि धर्मयाति यात्रैषे या धर्मयाति युद्धाश्रे योन्यता क्षत्रियस्न विद्यते क्षत्रियस्य न विद्यते यत्रुचासोपपन्नं स्वर्गद्वारमवावृतं सुगिनः क्षत्रियोः पार्थ लभन्ते युक्तमिश्रुतम् अदे अदचेतवमिमं धर्म्यं सङ्क्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापवाप्स्यसि अकीर्तञ्चापि भूतानि कश्यन्ति देव्ययां सम्भाविदश्च कीर्तिः मरणान्नतिदृच्यते भयात् राणाद् परदं मंस्यन्ते त्वां महारथः येषां च त्वां बहुमदः भूत्वा याससि लावकम् अवाश्यवातां च बहून् वदिष्यन्ति तवाहिताः नित्यन्तस्व समार्त्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखे दुःखे समे कृत्वा लाभालाभौ जयो युद्धदो युद्धाय युज्यस्व नैवं वाप्स्यसि एषा विहिता साङ्ख्ये बुद्धिर्योगे दिविमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसात्मिका बुद्धिः ये रेकः गुरुनन्दन बहुसा बहुशाखा ह्यानन्दा च बुद्धयो व्यवसायिनां यामि मां पुष्पपिता पितौ वाचं प्रदस्त्य प्रवदन्त्य विभषितः वे देव देवता तरतः पार्थ न्यान्यतस्तीदिवादिनः कामा कामात्मना स्वर्गपराः जन्मकर्मफलप्रदां क्रियाविशेषबहुलां योगैश्वर्यकदिं प्रति योगैश्वर्यप्रसक्तानां तया बृहद चेदशां व्यवसात्मिका बुद्धिः सामौद् न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निद्वन्द्वो नित्य सत्वस्तः निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वदः संब्लुदोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानन्तः कर्मण्येवाधिकारस्ते ममा मा फलेषु कदाचन मा कर्मफलहे
मा कर्मफले हेतुर्भुः मा ते सङ्गोऽत्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धयो समभूत्वा समत्वयि योग उच्यते दूर दूरेण ह्यवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमद्विद्धि कृपा कृपानः फल हेतव हेतवः बुद्धियुक्तो जहातीह उभे उभे सुहृद दुष्कृते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजन् बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं पदं कच्छन्त यानमयम् यदा देमोह कलिदं बुद्धिर्व्यदिदरिष्यति तथा कन्दासि निर्वेदं श्रोद्वयस्य त्रिदस्य च श्रुति विप्रतिपन्नाते यदास्ता यदास्तायस् यतस्तस्यस्ति निश्चला समाधावशला बुद्धिः तथा योगमवाप्स्यसि स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितस्ति किं प्रपाशेष प्रपाशेष्ट किमासुद व्रजेत किं प्रपाशेत किमासुद व्रजेत किं श्रीभगवानुवाच प्रजाहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्य तोच्यते दुःखेष्वनुस्विग्नमनः सुखेषु विगतस्पृहः वीतरागभयोक्रोधः स्थिततेर्मुनिश्रुतय यस्वर् यस्वर्ता यस्वर्तरा स्वर्तरान भीष्णेः ददप्राप्य सुभासुभं नाभितन्ति न त्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानि च सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रजस्वर्जं रसोभ्य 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 परं दृष्ट्वा निवर्तते यततो यततोऽपि कौन्तेय पुरुषस्य विषसितः इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्तासीद मत्परः वचे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः सङ्गतेषु भजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृति भ्रंशात् बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागद्वेष वियुक्त
वियुक्तैस्तु विषयानिन्द्रियचरन् आत्मवश्यर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते। प्रसन्नचेतयो ह्यासु बुद्धिः पर्यवसिष्ठते। नास्ति पुत्रयुक्तस्य नासायुक्तस्य भावना। नासा भावयतः शान्तिः अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतं विधीयते तदस्य हरति प्रज्ञा प्रज्ञा वायुर्नवम वायुर्नावमिवाम्बसि। तस्मात् यस्य महाबाहो निगृहीतानि सर्वसः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी संयमी यं दस् यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। अपूर्यमान मल प्रतिष्ठ अपूर्यमानमशलं प्रतिष्ठं समुद्रमापः प्रविश्यन्ति यद्वत् तत्त्वकामयं प्रविश्यन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहया काम्य सर्वान् भौमान् चरति निःस्पृहः। निर्ममो निरहङ्कारः यः शान्तिमधिगच्छति। एषो ब्राह्मी स्थिति पार्थ नैनां प्राप्य स विमुक्ष्यति। स्थित्वा स्यामन्तकाले कालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच जायसि चेत् कर्मणस्ते मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकौ वदन निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भाद् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कच्छिष्णमपि जादुतिष्ठ यत् कर्म कृत् कार्यते ह्यवसः कर्म सर्वप्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिच्छाचार्यस्य उच्यते। यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विष्यते। नियतं कुरु कर्मत्वं कर्मजायो ह्यकर्मणः शरीरयात्राभिचेते न प्रसिद्धेन कर्मणः। यज्ञार्थान् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर।
सह यज्ञा प्रजा सृष्ट्वा पुरावास प्रजापतिः अनेन प्रसविष्यद्वं येषवोत्विष्टकामधुः देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयपरमवाप्स्यद इष्टान् भोगान् हि वो देवाः दासन्ते यज्ञभाविताः दैर्दत्ता न प्रदैव्यः यो भुङ्गे स्तेन एव सः यज्ञशिष्टानिशसन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते देत्वकं पापः ये पशन्यात्मककारणात् अन्नात् भवन्ति भूतानि पर्जन्यतन्न सम्भवः यज्ञात् भवति पर्जन्यः यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवः विद्धि ब्रह्माक्षर समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञप्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हयः अहायुरीन्द्रिरामः मोहं पार्थ स जीवति यस्वात्मरतिरेव स्यात् आत्मतृप्तिर्च मानवः आत्मन्येव आत्मन्येव एव आत्मन्येव स सन्तुष्टः तस्य कार्यान्न विद्यते नैव तस्य कृतेनार्थः नाकृतेनेन कच्छन न सास्य सर्वभूतेषु न सास्य सर्वभूतेषु कश्चिदर्थव्य कश्चिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्त्योऽख्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिं आस्थित कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहमेवापि पश्यन् कर्तुमर्हसि यत् यत्ततां यत्यथाचरति श्रेष्ठः तत्ते ते वेद धरो जनः स यत् प्रमाणं कुरुते लोकस्तनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानवाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि यदि हयहन्न वर्तेयं जादुकर्मण्यतन्त्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वसः युत्सीतेयुरिमे लोकाः न कुर्यां कर्म चेतहं सङ्गरस्य जगर्तास्याम् उपहन्यामि मा प्रजाः सक्ता कर्मन् विद्वांसः यदा कुर्वन्ति भारत कुर्यात् विद्वांसता शक्तः शिकीर्षुर्लोकसङ्ग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनां जोषयेत् सर्वकर्माणि विद्वान् युक्तश्च समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तद्विद्धु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्द विशालयेत् मयि सर्वाणि कर्माणि सन्न्यस्यात्मचेतसा निराशीर्निर्ममो भूत्वा युद्धयस्व विगदस्व विगदश्वर विगदश्वरः ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धोवन्तो न सूयन्तः मुच्यन्ते तेऽपि कर्मभिः ये ये
ये वेदव्यसूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढां तान् विद्धि नष्टान सेदसः सदृशं सदृशं श्रेष्ठदे श्रेष्ठदे स्वस्याः प्रकृतेनानवानपि सदृशं चेष्टदे स्वस्याः प्रकृतेनानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो विवस्वत् रागस्वेषो व्यवस्थितौ तयोर्न वसमाक्षेत् तयोर्न वसमाहच्छेत् तौ ह्यस्य परिपन्ति नौ श्रेयां स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अत केन प्रयुक्तोऽयं पापं शरदि पुरुषः अन्निच्छन्नभिवाष्णेय बलान् बला बलाद्दिव नियोजितः श्रीभगवानुवाच काम एषो क्रोध एषः रजोगुणसमुद्भवः महासनो महापाप्मा विद्येन भिद्येनमिह वैरिणं धूमेनाव्रियते वह्निः यदादर्शो मलेचन यदोल्बेनावृतो गर्भः तथा तेनेन तेन तथा तेनेन मावृतम् आवृतज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेचन इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत् एषः ज्ञानमावृत्तदेहिनं तस्मात् त्वमिन्द्रियान् यादौ नियंस परदर्शप पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुः इन्द्रियैप्यपरं मनः मनसस्तु परा बुद्धिः यो बुद्धिः परतस्तु सः एवं बुद्धिः परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ॐ तत्सत् इति ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ॐ कृष्णार्पणमस्तु।